ॐ श्रीमहालक्ष्मी अष्टकं नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते नमस्ते गरुडारूढे डोलासुरभयङ्करि सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करि सर्वदुःखहरे देवि महालक्ष्मी नमोऽस्तु ते सिद्धिबुद्धिप्रधे देवि भुक्तिमुक्तिप्रधायिनी मन्त्रमूर्ते सदा देवि महालक्ष्मी नमोऽस्तु ते आद्यान्तरहिते देवि आदिशक्ति महेश्वरी योगाग्ने योगसम्भूते महालक्ष्मी नमोऽस्तु ते महा स्थूलसूक्ष्ममहारौद्रे महाशक्ते महोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तु ते पद्मासनास्तिते देवि परब्रह्मस्वरूपिणि परमेशि जगन्माता महालक्ष्मी नमोऽस्तु ते श्वेताम्बरधरे देवि नानालङ्कारभूषिते जगत्तिते जगन्माता महालक्ष्मी नमोऽस्तु ते महालक्ष्म्याष्टकं स्तोत्रं यः पठेद्भक्तिमान्नरः सर्वसिद्धिमाप्नोति राज्यं प्राप्नोति सर्वधा एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यसमन्वितः त्रिकालं यः पठे नित्यं महाशत्रुविनाशनम् भवे नित्यं प्रसन्न वरदा शुभा